संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हमने तृतीया विभक्ति के बारे में जानकारी प्राप्त की। इस पाठ में उनका स्मरण करेंगे और चतुर्थी विभक्ति के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। आगच्छन्तु संस्कृत संभाषणस्य अभ्यासं कुर्मः। वयं पूर्वतन पाठे तृतीया विभक्तेः अभ्यासं कृतवन्तः। साधनवाचकस्य तृतीया विभक्तिः भवति, तथैव सः, विना इत्यनयोः प्रयोगे अपि तृतीया विभक्तिः भवति इति ज्ञातवन्तः। यथा सैनिकः खड्गैः प्रहरति, कृषिकः हलैः कर्षति, अर्चकः मालाभिः अलङ्करोति, माता फलैः रसं करोति, पिता पुत्रैः सह विहरति, शिशुः दुग्धेन विना रोदिति। द्विवचन रूपाणि अपि वयं ज्ञातवन्तः। इदानीं तस्मिन् विषये एव किञ्चिदिव अभ्यासं कुर्मः। यथा नेत्रेण नेत्राभ्यां, वयं नेत्राभ्यां पश्यामः। वयं काभ्यां पश्यामः? कर्णाभ्यां, पादाभ्यां, हस्ताभ्यां। इदानीं भवन्तः वाक्यानि वदन्तु। भवन्तः हस्ताभ्यां किं कुर्वन्ति? नेत्राभ्यां किं पश्यन्ति? कर्णाभ्यां किं शृण्वन्ति? भवन्तः वदन्तु। भवती वदतु। अहं पादाभ्यां कन्दुकं क्रीडामि। उत्तमम्। अहं कर्णाभ्यां संगीतं शृणोमि। उत्तमम्। अहं नेत्राभ्यां चित्रं पश्यामि। उत्तमम्। अहं पादाभ्यां विद्यालयं गच्छामि। अहं पादाभ्यां प्रहरामि। अहं कर्णाभ्याम् उत्तमविचारं शृणोमि। उत्तमम्। अहं हस्ताभ्यां पुस्तकं गृह्णामि। पुनः वदतु। अहं हस्ताभ्यां पुस्तकं गृह्णामि। जनाः हस्ताभ्यां देवं नमन्ति। उत्तमम्। वयम् इदानीं पुनरपि एकम् अभ्यासं कुर्मः। अत्र एकं फलकम् अस्ति। तत्र केचन शब्दाः सन्ति। सूच्यशब्दानाम् आधारेण भवन्तः वाक्यानि रचयन्तु। अत्र केचन पादाभ्यां चलन्ति, केचन पादैः चलन्ति। सम्यक् दृष्ट्वा वदन्तु। गजाः पादैः चलन्ति। वदन्तु। अश्वाः मनुष्याः खञ्जाः बकाः वानराः। उत्तमम्। जनाः वनमानवाः शुकाः चटकाः इदानीं
नूतनम् एकम् अंशं जानीमः। अहं ददामि, अहं सञ्जयाय दण्डं ददामि, सञ्जयाय दण्डं ददामि, अहम् अश्विन् कुमाराय सुधाखण्डं ददामि, अश्विन् कुमाराय सुधाखण्डं ददामि। सञ्जयः सञ्जयाय, अश्विन् कुमारः अश्विन् कुमाराय, गोविन्दः गोविन्दाय, गृहिणी गृहिणी भिक्षुकाय आहारं ददाति, गृहिणी भिक्षुकाय आहारं ददाति, भिक्षुकाय। एकलव्यः एकलव्यः द्रोणाय अंगुलीं दत्तवान्, एकलव्यः द्रोणाय अंगुलीं दत्तवान्, द्रोणाय। जब किसी को कुछ दिया जाता है तब जिसको दिया जाता है उसका चतुर्थी विभक्ति होती है। जैसे बालकाय पुस्तकं ददामि। शिक्षकः शिक्षकः छात्राय पुस्तकं ददाति, शिक्षकः छात्राय पुस्तकं ददाति, छात्रः छात्राय। नायकः रामः कृष्णः शिष्यः गायकः भिक्षुकः सेवकः रामः मित्रं युवकः युवकः मित्राय फलं ददाति, युवकः मित्राय फलं ददाति, मित्रं मित्राय। नटः नटाय, गायकः गायकाय, मित्रं मित्राय। एतानि सर्वाणि अपि चतुर्थी विभक्ति रूपाणि। वयं यदा ददाति इति क्रियापदस्य उपयोगं कुर्मः तदा यस्मै दीयते तत्र चतुर्थी विभक्तिः भवति। यथा नटाय चतुर्थी विभक्ति रूपम् अस्ति, गायकाय, मित्राय, गोविन्दः गोविन्दाय, रामः मित्रं मित्राय। अहं वन्दनायै उपनेत्रं ददामि, अहं वन्दनायै उपनेत्रं ददामि, अहं नव्यायै मापिकां ददामि, नव्यायै मापिकां ददामि।
वंदना वंदनायै, लता माला गीता सुधा शांतला ममता मालिनी मालिन्यै, मालिनी माता पुत्री, माता पुत्र्यै मधुरं ददाति, माता पुत्र्यै मधुरं ददाति, पुत्री पुत्र्यै। पतिः पत्न्यै शाटिकां ददाति, पतिः पत्न्यै शाटिकां ददाति, पत्नी पुत्री मालिनी मालिन्यै, मालिनी पार्वती सरस्वती लता लतायै, नटी नट्यै, लता लतायै, नटी नट्यै। एवं चतुर्थी विभक्ति रूपाणि भवन्ति। इदानीम् अहं प्रश्नं पृच्छामि, भवन्तः उत्तराणि वदन्तु। यत्र चतुर्थी विभक्ति रूपम् अस्ति, माता पुत्राय किं किं ददाति? भवन्तः वदन्तु, भवती वदतु। माता पुत्राय स्नेहं ददाति। उच्चैः वदतु। माता पुत्राय स्नेहं ददाति। उत्तमम्। माता पुत्राय वात्सल्यं ददाति। उत्तमम्। माता पुत्राय दुग्धं ददाति। उत्तमम्। भवान् वदतु। माता पुत्राय प्रीतिं वदति। प्रीतिं ददाति। पुनः वदतु। माता पुत्राय प्रीतिं ददाति। उत्तमम्। माता पुत्राय वस्त्रं ददाति। माता पुत्राय आहारं ददाति। भवान् सुधाखण्डं ददातु। अहं शिक्षिकायै सुधाखण्डं ददामि। उत्तमम्। अहं भगिन्यै दण्डं ददामि। उत्तमम्। अहं शान्तलायै उपनेत्रं ददामि। शान्तलायै। पुनः वदतु। अहं शान्तलायै उपनेत्रं ददामि। उत्तमम्। अहं भवत्यै मापिका ददामि। मापिकां ददामि। अहं भवत्यै मापिकां ददामि। उत्तमम्। शान्तला शान्तलायै। शिक्षिका भवती इदानीं भवन्तः वाक्यानि वदन्तु। कः कस्मै किं ददाति? भवन्तः वदन्तु। भवती वदतु। पिता भगिन्यै धनं ददाति। उत्तमम्। अहं मित्राय पुस्तकं ददामि। लता मालाय वस्त्रं ददाति। लता मालायै। पुनः वदतु। लता मालायै वस्त्रं ददाति। अधिकारी सेवकाय धनं ददाति। शिक्षकः छात्रां विद्यां ददाति। शिक्षकः छात्राय विद्यां ददाति। शिक्षकः छात्राय विद्यां ददाति। कृष्णः रामाय उपनेत्रं ददाति। कृष्णः। पुनः कृष्णः रामाय उपनेत्रं ददाति। छात्रः शिक्षकाय मधुरं ददाति। अग्रजः अनुजायै लेखनीं ददाति। अहं भगिन्यै पुस्तकं ददामि। उत्तमम्। भवान् वदतु। अहं मित्राय कन्दुकं ददामि। सीता सख्याय धनं ददाति। सीता सख्यै। सीता सख्यै धनं ददाति।
अहं भिक्षुकाय धनं ददामि। शिक्षकः छात्राय सुधाखण्डं ददाति। भगिनी अनुजाय वस्त्रं ददाति। पुनीतः सन्तोषाय उपनेत्रं ददाति। उत्तमम्। माता भिक्षुकाय आहारं ददाति। अहम् अनुजाय घटीं ददामि। अहं मित्राय पुस्तकं ददामि। उत्तमम्। इदानीम् एकम् अभ्यासं कुर्मः। अहं कतिचन शब्दान् वदामि, भवन्तः समीचीनं रूपं योजयित्वा वाक्यानि रचयन्तु। यथा आचार्यः शिष्यः ज्ञानं ददाति इति अहं वदामि। भवन्तः आचार्यः शिष्याय ज्ञानं ददाति वदन्तु। आचार्यः शिष्यः। गोविन्दः राकेशः फलं ददाति। गौरी बालकः कन्दुकं ददाति। लता गीता पुष्पं ददाति। लता गीतायै पुष्पं ददाति वदन्तु। सुधा शारदा कंकणं ददाति। माता पुत्री दुग्धं ददाति। पुत्री पुत्र्यै। पुनः वदन्तु। माला पार्वती मधुरं ददाति। वंदना सखी पत्रं ददाति। अनिता भारती संदेशं ददाति। अकारांत पुल्लिंग शब्दों का चतुर्थी विभक्ति रूप रामाय कृष्णाय ऐसे होते हैं और आकारांत ईकारांत स्त्रीलिंग रमाये सीताये पार्वत्ये ऐसे होते हैं। वयम् इदानीम् एकं सुभाषितं शृणुमः। प्रणयो मरणान्तस्यात्। प्रणयो मरणान्तस्यात्। कोपस्तु क्षणभङ्गुरः। उपदेशो यथा कालम्। विद्वेषो न कदाचन। प्रणयो मरणान्तस्यात्। कोपस्तु क्षणभङ्गुरः। उपदेशो यथा कालम्। विद्वेषो न कदाचन। विद्वेषो न कदाचन। इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति। अस्माकं जीवने स्नेहः आजीवनं भवेत्। यदि वयं स्नेहं न कुर्मः तर्हि जनाः अपि अस्माकं विषये स्नेहं न्यूनीकुर्वन्ति। एवं स्नेहः आजीवनं तिष्ठेत्, किन्तु कोपः क्षणकालमात्रं भवेत्। यदि कोपः दीर्घकालं तिष्ठति तर्हि द्वेष असूयादयः गुणाः अस्मासु वासं कुर्वन्ति। अतः कोपः प्रयत्नेन क्षणमात्रेण एव निवारणीयः। यदि सर्वदा अपि उपदेशः क्रियते तर्हि
जनाः अस्मासु अनादरं प्रकटयन्ति एव। अतः उचिते काले यदा आवश्यकं तदा एव उपदेशः करणीयः। विद्वेषः तु जीवने कदापि न करणीयः एव। एवं सदा स्नेहं प्रदर्शयन्तः, द्वेषं कदापि अकुर्वन्तः, आगतं कोपं क्षणाभ्यन्तरे एव विस्मरन्तः, यथोचितं यथाकालम् उपदेशं कुर्वन्तः यदि वयं जीवेम तर्हि अस्माकं जीवनम् उत्तमं स्यात्। सुभाषित का अर्थ, किसी व्यक्ति के साथ स्नेह हुआ तो वह मरण पर्यंत होना चाहिए और कोप तो दीर्घकाल नहीं रहना चाहिए। किसी को उपदेश देना है तो वह समय पर देना चाहिए, विद्वेष तो कभी नहीं करना चाहिए। अहम् इदानीम् एकां कथां कथयामि, सावधानं शृण्वन्तु। कश्चित् राजा आसीत्। तस्य वृद्धः मन्त्री दिवङ्गतः अभवत्। तदा राजा मन्त्रिणः पुत्रमेव तस्य स्थाने नियुक्तं कृतवान्। यद्दिने मन्त्रिकुमारः मन्त्रिपदव्यां नियुक्तः अभवत्, तद्दिने एव काचित् समस्या उद्भूता। राज्यस्य करसंग्रहणाधिकारी धनेन सह पलायनं कृतवान् आसीत्। राजा तस्य स्थाने नूतन अधिकारिणं नियोक्तुम् इष्टवान्। अतः मन्त्रिकुमारम् आहूय उक्तवान्, भोः, अहं कञ्चित् नूतनं करसंग्रहणाधिकारित्वेन नियोक्तुम् इच्छामि। यम् अहं नियोजयिष्यामि सः प्रामाणिकः, दक्षः च भवेत्। भवान् तादृशं नियोक्तुं शक्नोति किम्? भवतः पिता यदि अभविष्यत् तर्हि एतादृशी चिन्ता एव न अभविष्यत् इति। तदा नूतनः मन्त्री उक्तवान्, प्रभो, सडिन्निवघोषम् एतां वार्तां सर्वत्र प्रसारयतु। जनाः आगच्छन्तु, अहं चयनं करिष्यामि इति। तदा महाराजः तथैव कारितवान्। 10 जनाः आगताः। नूतनः मन्त्री तान् उद्दिश्य उक्तवान्, भोः, भवद्भिः इदानीं महाराजः द्रष्टव्यः। भवन्तः सर्वे अपि तम् अन्धकारमयं प्रकोष्ठम् अतिक्राम्य गच्छन्तु, तत्र महाराजः भविष्यति इति। अस्तु इति वदन्तः ते सर्वे अपि तेन सूचितेन मार्गेण तत्र गतवन्तः। मन्त्री तु पूर्वमेव तत्र गत्वा स्थितवान् आसीत्, यत्र महाराजः आसीत्। 10 जनाः मन्त्रिणा सूचितं स्थानम् अङ्गीकृत्य तत्रैव आगताः। तदा मन्त्री उक्तवान्, इदानीं भवद्भिः राजानं परितः 10 प्रदक्षिणाः करणीयाः, अनन्तरमेव सन्दर्शनकार्यक्रमः भविष्यति इति। तदा तत्सर्वं श्रुत्वा तेषु एकः एव अग्रे आगतवान्, राजानं परितः प्रदक्षिणाः कृतवान्। किन्तु अन्ये सर्वे अपि मौनेन तत्रैव स्थितवन्तः। यः प्रदक्षिणां कृतवान् तमेव प्रदर्श्य मन्त्री उक्तवान्, अयमेव प्रामाणिकः, एतमेव अधिकारी स्थाने नियोजयतु इति। तदा राजा आश्चर्येण दृष्टवान्। मन्त्री तद् उक्तवान्, भोः, एतेषाम् आगमनमार्गे अहं रजतनाणकानां राशिद्वयं कारितवान् आसम्। एतस्मात् ऋते अन्ये सर्वेपि नाणकानि कोशे पूरितवन्तः। अतः प्रदक्षिणाकरणसमये शब्दः भवति इति भीत्या प्रदक्षिणाकरणं निराकृतवन्तः इति। तदा राजा तान् 9 जनान् अपि दृष्टवान्। ते सर्वे अपि लज्जया शिरः अवनमय्य स्थितवन्तः। महाराजः सत्यं ज्ञात्वा यः प्रामाणिकः आसीत् तमेव करसंग्रहण अधिकारित्वेन
नियुक्तवान्। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।